वृणीमहे गादिं यज्ञाय दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं विजातभेषजम् तन्नो अस्मद्भिर्महे चतुष्पदे ॐ शान्तिः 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 शन्नो मित्रः शं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मासि ऋतमस्यामि सत्यं वदिष्यामि सत्यं वदिष्यामि तन्मामवते तद्वक्तारमवते अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 शन्नो मित्रः शं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिशं वेदमवादिशं सत्यमवादिशं तन्वामावीत् तद्भक्तारमावीत् आवेद्भक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 नमो वाचयाचोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमर्षभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो ऋषयो मन्त्रकृतो मन्त्रपति पदा दुर्वाहृषेन् मन्त्रकृतो मन्त्रपतेन् पदादां वैश्वदेवी वाचमुद्यासकं दुष्टान् देवेभ्यः शर्म मेद्यो शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मादुपस्करणं प्रजायै पशूनां भूयात् प्रजायै पशूनां भूयात् अनु विद्योर्मावादं प्राणावानौ मामाहाविष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवतीं देवेभ्यो वाचमुद्यासकं मनुष्येभ्यस्त्वं देव अवन्तु शोभायै पितरोऽनुवदन्तु ॐ शान्तिः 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 शन्नो वातः पवतां मातरिष्वा शन्नस्तवतु आनिशं भवन्तु नश्यतुं रात्रिप्रतिधीयताम् शमुनानो समादित्य उदे पुनः शिवा नश्यन्तमा भवसुररेखा सरस्वती मा देव्यो मसन्दृशे इडायेवास्तु दिवास्तु मध्वास्तु मन्तो भूयास्तु मावास्तु निस्मज्ञवास्तस्य भूयाभ्यो द्वे श्रियं च वयं दृश्मः आपोषयं प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठाया प्रतिष्ठस्स भूयाद्योऽस्मान् द्वे श्रियं च वयं दृश्मः मञ्जलन्लो इल्लेरदाचन महेरणाय चक्षसे यो वशिवतमोरसस्तस्य भाजयते हनः उषधीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वता आपो जनयता जनः पृथिवी शान्ता साग्निना शान्ता स्वामे शान्ता उषगं शमयतो
अन्तरिक्षगं